भव्यम् उतानुरोतत्वस्येकानो यदन्ये नातिरोहति एतावानस्य महिमातो मृतान्निमि त्रिपादूर्द्वौ पुरुषपादोस्येहा भवत्पुनाः ततो विश्वं व्यक्रामत्साशनानशने अभि तस्माद् विराय जायत विराजो अधिपुरुषः स जातो अत्यरिष्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमता वसन्तो अस्यासीनाज्वीष्म शरद्धविः त्वयि यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साद्यर्षायश्च ये तस्माद्यज्ञा सर्वभूतः संहृतम् वृषराज्यम् पशूनांश्चक्रे वायव्यानारण्यान् ग्राम्याश्च ये तस्माद्यज्ञा सर्वहुतरुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्यजस्तस्मादजायत तस्मादश्वा अजायन्त ये केचो भयादतः गावो हयज्ञिरे तस्माद्तस्माज्जाता अजावया मुखन्तिमस्य कौ बाहूरूपा उच्येते ब्राह्मणोऽस्य मुखमासि बाहूराजन्यः कृतः ऊरूदस्य यद्वैश्य पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षो सूर्यो अजायत मुखारिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाल्या आसीदन्तरिक्षं शीर्ष्णोऽज्ञौ समावर्तत परिभ्यां भूमिर्दिशश्रोत्रा लोकाम् अकल्पयन् सप्तास्या सन्परितयस्त्रिः सप्त समिधः कृताः देवाय यज्ञन्तान् वाना अबध्नन् पुरुषम् पशुम् यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमा यत्र पूर्व